Jai Shri Krishna. This video is for Gita Olympiad 2025. Om Shri Paramatmane Namaha. Shrimad Bhagavad Gita Atha Navamodhyayah. Shri Bhagavan Vacha Idantu te guhyatamam प्रवक्ष्याम्यनसूयवे ज्ञानविज्ञानसहितै यज्ञात्वा मोक्ष्यसे शुभात् राजविद्या राजगुह्यं पवित्रमिदमुक्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धानाः पुरुषा धर्मस्यास्य स्मरन्तप अप्राप्यमाननिवर्तन्ते मृत्यु संसारवर्त्मनि मया तत्मिदं सर्वै जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहन्तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्न च भूतस्थो ममात्मा भूतभावनः यथाकाश स्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय. जय श्री कृष्ण.